चरकसंहिता सूत्रस्थानं पञ्चविंशोऽध्यायः। यज्ञः पुरुषीयः। अथातो यज्ञः पुरुषीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। पुरा प्रत्यक्षधर्माणं भगवन्तं पुनर्वसुं समेतानां महर्षीणां प्रादुरासीदियं कथा। आत्मेन्द्रियमनोर्थानां योऽयं पुरुषसंज्ञकः राशिरस्यामयानां च प्रागुत्पत्तिविनिश्चये। तदन्तरं काशीपतिर्वामको वाक्यमर्थवित् व्याजहारर्षिसमितिमुपसृत्याभिवाद्य च किन्नु भोः पुरुषो यज्ञस्तज्जास्तस्यामयाः स्मृताः न वेत्युक्ते नरेन्द्रेण प्रोवाचर्षीन् पुनर्वसुः। सर्व एवामितज्ञानविज्ञानच्छिन्नसंशयाः भवन्तश्छेत्तुमर्हन्ति काशीराजस्य संशयम्। पारीक्षिस्तत्परीक्ष्याग्रे मौद्गल्यो वाक्यमब्रवीत् आत्मजः पुरुषो रोगाश्चात्मजाः कारणं हि सः। स चिनोत्युपभुङ्क्ते च कर्म कर्मफलानि च नैऋते चेतनाधातोः प्रवृत्तिः सुखदुःखयोः। शरलोमा तु नेत्याह न ह्यात्मात्मानमात्मना योजयेद्व्याधिभिर्दुःखैर्दुःखद्वेषी कदाचन। रजस्तमोभ्यां तु मनः परीतं सत्त्वसंज्ञकं शरीरस्य समुत्पत्तौ विकाराणां च कारणम्। वार्योविदस्तु नेत्याह न ह्येकं कारणं मनः नर्ते शरीराच्छारीररोगा न मनसः स्थितिः। रसजानि तु भूतानि व्याधयश्च पृथग्विधाः आपो हि रसवत्यस्ताः स्मृता निर्वृत्तिहेतवः। हिरण्याक्षस्तु नेत्याह न ह्यात्मा रसजः स्मृतः नातीन्द्रियं मनः सन्ति रोगाः शब्दादिजास्तथा। षड्धातुजस्तु पुरुषो रोगाः षड्धातुजास्तथा राशिः षड्धातुजो येष सांख्यैराद्यैः प्रकीर्तितः। तथा ब्रुवाणं कुशिकमाह तन्नेति कौशिकः कस्मान्माता पितृभ्यां हि विना षड्धातुजो भवेत्। पुरुषः पुरुषाद् गौर्गोरश्वादश्वः प्रजायते पित्र्या मेहादयश्चोक्ता रोगास्तावत्र कारणम्। भद्रकाप्यस्तु नेत्याह नैहन्धोऽन्धात् प्रजायते मातापित्रोरपि च ते प्रागुत्पत्तिर्न युज्यते। कर्मजस्तु मतो जन्तुः कर्मजास्तस्य चामयाः नैऋते कर्मणो जन्म रोगाणां पुरुषस्य वा। भरद्वाजस्तु नेत्याह कर्ता पूर्वं हि कर्मणः दृष्टन्न चाकृतं कर्म यस्य स्यात् पुरुषः फलम्। भावहेतुः स्वभावस्तु व्याधीनां पुरुषस्य च खरद्रवचलोष्णत्वं तेजोन्तानां यथैव हि। काङ्कायनस्तु नेत्याह न ह्यारम्भफलं भवेत् भवेत् स्वभावाद् भावानामसिद्धिः सिद्धिरेव वा। स्रष्टा त्वमितसङ्कल्पो ब्रह्मापत्यं प्रजापतिः चेतनाचेतनस्यास्य जगतः सुखदुःखयोः। तन्नेति भिक्षुरात्रेयो नैहपत्यं प्रजापतिः प्रजाहितैषी सततं दुःखैर्युञ्जादसाधुवत्। कालजस्त्वेव पुरुषः कालजास्तस्य चामयाः जगत्कालवशं सर्वं कालः सर्वत्र कारणम्। तथर्षीणां विवदतामुवाचेदं पुनर्वसुः मैवं वोचत तत्त्वं हि दुष्प्रापं पक्षसंश्रयात्।
वादान् सप्रतिवादान् हि वदन्तो निश्चितानिव पक्षान्तन्नैव गच्छन्ति तिलपीडकवद् गतौ। मुक्त्वैवं वादसङ्घट्टमध्यात्ममनुचिन्त्यतां नाविधूते तमः स्कन्धे ज्ञेये ज्ञानं प्रवर्तते। येषामेव हि भावानां सम्पत्संजनयेन्नरं तेषामेव विपद्व्याधीन् विविधान् समुदीरयेत्। अथात्रेयस्य भगवतो वचनमनुनिशम्य पुनरेव वामकः काशीपतिरुवाच भगवन्तमात्रेयं भगवन् सम्पन्निमित्तजस्य पुरुषस्य विपन्निमित्तजानाय च रोगाणां किमभिवृद्धिकारणमिति। तमुवाच भगवानात्रेयः हिताहारोपयोग एक एव पुरुषवृद्धिकरो भवति अहिताहारोपयोगः पुनर्व्याधिनिमित्तमिति। एवं वादिनं भगवन्तमात्रेयमग्निवेश उवाच कथमिह भगवन् हिताहितानाम् आहारजातानां लक्षणमनपवादमभिजानीमहे। हितसमाख्यातानाम् आहारजातानाम् अहितसमाख्यातानां च मात्राकालक्रियाभूमिदेहदोषपुरुषावस्थान्तरेषु विपरीतकारित्वमुपलभामः इति। तमुवाच भगवानात्रेयः यदाहारजातमग्निवेश समांश्चैव शरीरधातून् प्रकृतौ स्थापयति विषमांश्च समीकरोति इत्येतद्हितं विद्धि। विपरीतं त्वहितमिति। इत्येतद्हिताहितलक्षणमनपवादं भवति। एवं वादिनै च भगवन्तमात्रेयमग्निवेश उवाच भगवन् न त्वेतदेवमुपदिष्टं भूयिष्ठकल्पाः सर्वभिषजो विज्ञास्यन्ति। तमुवाच भगवानात्रेयः येषां हि विदितमाहारतत्त्वमग्निवेश गुणतो द्रव्यतः कर्मतः सर्वावयवशश्च मात्रादयो भावाः त एतदेवमुपदिष्टं विज्ञातुमुत्सहन्ते। यथा तु खल्वेतदुपदिष्टं भूयिष्ठकल्पाः सर्वभिषजो विज्ञास्यन्ति तथैतदुपदेक्ष्यामो मात्रादीन् भावान् अनुदाहरन्तः। तेषां हि बहुविधविकल्पा भवन्ति। आहारविधिविशेषांस्तु खलु लक्षणतश्चावयवतश्चानुव्याख्यास्यामः। तद्यथा आहारत्वमाहारस्यैकविधमर्थाभेदात् स पुनर्द्वियोनिः स्थावरजङ्गमात्मकत्वात् द्विविधप्रभावः हिताहितोदर्कविशेषात् चतुर्विधोपयोगः पानाशनभक्ष्यलेह्योपयोगात् षडास्वादः रसभेदतः षड्विधत्वात् विंशतिगुणः गुरुलघुशीतोष्णस्निग्धरूक्ष मन्दतीक्ष्ण स्थिरसरमृदुकठिन विशदपिच्छिल श्लक्ष्ण खरसूक्ष्म स्थूलसान्द्र द्रवानुगमात् अपरिसङ्ख्येयविकल्पः द्रव्यसंयोगकरणबाहुल्यात् तस्य खलु ये ये विकारावयवा भूयिष्ठमुपयुज्यन्ते भूयिष्ठकल्पानां च मनुष्याणां प्रकृत्यैव हिततमाश्चाहिततमाश्च तान्स्तान् यथावदुपदेक्ष्यामः। तद्यथा लोहितशालयः शूकधान्यानां पथ्यतमत्वे श्रेष्ठतमा भवन्ति मुद्गाः शमीधान्यानाम् आन्तरिक्षमुदकानां सैन्धवन् लवणानां जीवन्ती शाकं शाकानाम् ऐणेयं मृगमांसानां लावः पक्षिणां गोधा बिलेशयानां रोहितो मत्स्यानां गव्यं सर्पिः सर्पिषां गोक्षीरं क्षीराणां तिलतैलं स्थावरजातानां स्नेहानां वराहवसा आनूपमृगवसानां चुलुकीवसा मत्स्यवसानां पाकहंसवसा जलचरविहङ्गवसानां
कुक्कुटवसा विष्किरशकुनिवसानाम् अजमेदः शाखामेधसां शृङ्गवेरङ्कन्दानां मृद्विकाफलानां शर्करेक्षुविकाराणाम् इति प्रकृत्यैव हिततमानाम् आहारविकाराणां प्राधान्यतो द्रव्याणि व्याख्यातानि भवन्ति। अहिततमानि उपदेक्ष्यामः। यवकाः शूकधान्यानाम् अपथ्यतमत्वेन प्रकृष्टतमा भवन्ति। माषाः शमीधान्यानां वर्षानादेयमुदकानाम् ऊषरल्लवणानां सर्षपशाकं शाकानां गोमांसं मृगमांसानां काणकपोतः पक्षिणां भेको बिलेशयानां चिलिचिमो मत्स्यानाम् आविकं सर्पिः सर्पिषाम् अविक्षीरं क्षीराणां कुसुम्भस्नेहः स्थावरस्नेहानां महिषवसा आनूपमृगवसानां कुम्भीरवसा मत्स्यवसानां काकमद्गुवसा जलचरविहङ्गवसानां चटकवसा विष्किरशकुनिवसानां हस्तिमेधः शाखामेधसां निकुचं फलानाम् आलुकं कन्दानां फाणितमिक्षुविकाराणाम् इति प्रकृत्यैव अहिततमानाम् आहारविकाराणां प्रकृष्टतमानि द्रव्याणि व्याख्यातानि भवन्ति इति हिताहितावयवो व्याख्यात आहारविकाराणाम्। अतो भूयः कर्मौषधानाय च प्राधान्यतः सानुबन्धानि द्रव्याणि अनुव्याख्यास्यामः। तद्यथा अन्नौ वृत्तिकराणां श्रेष्ठम् उदकमाश्वासकराणां सुराश्रमहराणां क्षीरैर्जीवनीयानां मांसं ब्रूहणीयानां रसस्तर्पणीयानां लवणमन्नद्रव्यरुचिकराणाम् अम्लं हृद्यानां कुक्कुटो बल्यानां नक्ररेतो वृष्याणां मधु श्लेष्मपित्तप्रशमनानां सर्पिर्वातपित्तप्रशमनानां तैलं वातश्लेष्मप्रशमनानां वमनं श्लेष्महराणां विरेचनं पित्तहराणां बस्तिर्वातहराणां स्वेदो मार्दवकराणां व्यायामः स्थैर्यकराणां क्षारः पुंस्त्वोपघातिनां तिन्दुकमनन्नद्रव्यरुचिकराणाम् आमङ्कपित्थमकण्ठ्यानाम् आविकं सर्पिरहृद्यानाम् अजाक्षीरं शोषघ्नस्तन्यसात्म्यरक्तसाङ्ग्राहिकरक्तपित्तप्रशमनानाम् अविक्षीरं श्लेष्मपित्तजननानां महिषीक्षीरं स्वप्नजननानां मन्दकन्दधि अभिष्यन्दकराणां गवेधुकान्नं कर्षणीयानाम् उद्दालकान्नौ विरूक्षणीयानाम् इक्षुर्मूत्रजननानां यवाः पुरीषजननानां जाम्बवं वातजननानां शष्कुल्यः श्लेष्मपित्तजननानां कुलत्था अम्लपित्तजननानां माषाः श्लेष्मपित्तजननानां मदनफलं वमनास्थापनानुवासनोपयोगिनां त्रिवृत्सुखविरेचनानां चतुरङ्गुलो मृदुविरेचनानां स्नुक्पयस्तीक्ष्णविरेचनानां प्रत्यक्पुष्पा शिरोविरेचनानां विडङ्गं कृमिघ्नानां शिरीषो विषघ्नानां खदिरः कुष्ठघ्नानां रास्ना वातहराणाम् आमलकं वयस्थापनानां हरितकीपथ्यानाम् एरण्डमूलं वृष्यवातहराणां पिप्पलीमूलं दीपनीय पाचनीय आनाहप्रशमनानां चित्रकमूलं दीपनीय पाचनीय गुदशोथार्षः शूलहराणां पुष्करमूलं हिक्काश्वासकासपार्श्वशूलहराणां मुस्तं साङ्ग्राहिकदीपनीयपाचनीयानाम् उदीच्यं निर्वापणदीपनीयपाचनीयच्छर्यतीसारहराणां
कट्वङ्गं साङ्ग्राहिकपाचनीयदीपनीयानाम् अनन्ता साङ्ग्राहिकरक्तपित्तप्रशमनानाम् अमृता साङ्ग्राहिकवातहरदीपनीयश्लेष्मशोणितविबन्धप्रशमनानाम् बिल्वं साङ्ग्राहिकदीपनीयवातकफप्रशमनानाम् अतिविषा दीपनीयपाचनीयसाङ्ग्राहिकसर्वदोषहराणाम् उत्पलकुमुदपद्मकेजल्कः साङ्ग्राहिकरक्तपित्तप्रशमनानाम् दुरालभा पित्तश्लेष्मप्रशमनानाम् गन्धप्रियङ्गुः शोणितपित्तातियोगप्रशमनानाम् कुटजत्वक् श्लेष्मपित्तरक्तसाङ्ग्राहिकोपशोषणानाम् काश्मर्यफलं रक्तसाङ्ग्राहिकरक्तपित्तप्रशमनानाम् पृश्निपर्णि साङ्ग्राहिकवातहरदीपनीयवृष्याणाम् विदारिगन्धा वृष्यसर्वदोषहराणाम् बला साङ्ग्राहिकबल्यवातहराणाम् गोक्षुरको मूत्रकृच्छ्रानिलहराणाम् हिङ्गुनिर्यासश्छेदनीयदीपनीयानुलोमिकवातकफप्रशमनानाम् अम्लवेतसो भेदनीयदीपनीयानुलोमिकवातश्लेष्महराणाम् यावशूकः स्रंसनीयपाचनीयार्शोघ्नानाम् तक्राभ्यासो ग्रहणीदोषशोफार्शो घृतव्यापत्प्रशमनानाम् क्रव्यान्मांसरसाभ्यासो ग्रहणीदोषशोषार्शोघ्नानाम् क्षीरघृताभ्यासो रसायनानाम् समघृतसक्तुप्राशाभ्यासो वृष्योदावर्तहराणाम् तैलगण्डूषाभ्यासो दन्तबलरुचिकराणाम् चन्दनं दुर्गन्धहरदाहनिर्वापणलेपनानाम् रास्नागुरुणि शीतापनयनप्रलेपनानाम् लामज्जकोशीरन् दाहत्वक्दोष स्वेदापनयनप्रलेपनानाम् कुष्ठं वातहराभ्यङ्गोपनाहोपयोगिनाम् मधुकैचक्षुष्यवृष्यकेश्यकण्ठ्यवर्ण्यविरजनीयरोपणीयानाम् वायुः प्राणसंज्ञाप्रदानहेतूनाम् अग्निरामस्तम्भशीतशूलोद्वेपनप्रशमनानाम् जलं स्तम्भनीयानाम् मृद्भृष्टलोष्ट्रनिर्वापितमुदकं तृष्णाच्छर्द्यतियोगप्रशमनानाम् अतिमात्राशनमामप्रदोषहेतूनाम् यथाग्न्यभ्यवहारोऽग्निसन्धुक्षणानाम् यथा सात्म्यै चेष्टाभ्यवहारौ सेव्यानाम् कालभोजनमारोग्यकराणाम् तृप्तिराहारगुणानाम् वेगसन्धारणमनारोग्यकराणाम् मद्यं सौमनस्य जननानाम् मद्याक्षेपो धीधृतिस्मृतिहराणाम् गुरुभोजनं दुर्विपाककराणाम् एकाशनभोजनं सुखपरिणामकराणाम् स्त्रीष्वतिप्रसङ्गः शोषकराणाम् शुक्रवेगनिग्रहः शाण्ड्यकराणाम् पराघातनमन्नाश्रद्धाजननानाम् अनशनमायुषो ह्रासकराणाम् प्रमिताशनं कर्षणीयानाम् अजीर्णाध्यशनं ग्रहणीदूषणानाम् विषमाशनमग्निवैषम्यकराणाम् विरुद्धवीर्याशनं निन्दितव्याधिकराणाम् प्रशमः पथ्यानाम् आयासः सर्वापथ्यानाम् मिथ्यायोगो व्याधिकराणाम् रजस्वलाभिगमनमलक्ष्मीमुखानाम् ब्रह्मचर्यमायुष्याणाम् परदाराभिगमनमनायुष्याणाम् संकल्पो वृष्याणाम् दौर्मनस्यमवृष्याणाम् अयथाबलमारम्भः प्राणोपरोधिनाम् विषादो रोगवर्धनानाम् स्नानं श्रमहराणाम् हर्षः प्रीणनानाम् शोकः शोषणानाम् निवृत्तिः पुष्टिकराणाम् पुष्टिः स्वप्नकराणाम् अतिस्वप्नस्तन्द्राकराणाम् सर्वरसाभ्यासो बलकराणाम् एकरसाभ्यासो दौर्बल्यकराणाम् गर्भशल्यमाहार्याणाम् अजीर्णमुद्धार्याणाम् बालो
मृदुभेषजीयानां वृद्धो याप्यानां गर्भिणी तीक्ष्णौषधव्यवायव्यायामवर्जनीयानां सौमनस्यं गर्भधारणानां सन्निपातो दुश्चिकित्सानाम् आमो विषमचिकित्सानां ज्वरो रोगाणां कुष्ठं दीर्घरोगाणां राजयक्ष्मा रोगसमूहानां प्रमेहोनुषङ्गिणां जलौकसोऽनुशस्त्राणां बस्तिस्तन्त्राणां हिमवानौषधिभूमीनां सोम ओषधीनां मरुभूमिरारोग्यदेशानाम् अनूपोहितदेशानां निर्देशकारित्वमातुरगुणानां भिषक्चिकित्साङ्गानां नास्तिकोवर्ज्यानां लौल्यङ्क्लेशकराणाम् अनिर्देशकारित्वमरिष्टानाम् अनिर्वेदो वार्तलक्षणानां वैद्यसमूहो निःसंशयकराणां योगो वैद्यगुणानां विज्ञानमौषधीनां शास्त्रसहितस्तर्कः साधनानां सम्प्रतिपत्तिः कालज्ञानप्रयोजनानाम् अव्यवसायः कालातिपत्तिहेतूनां दृष्टकर्मता निःसंशयकराणाम् असमर्थता भयकराणां तद्विद्यसम्भाषा बुद्धिवर्धनानाम् आचार्यः शास्त्राधिगमहेतूनाम् आयुर्वेदोऽमृतानां सद्वचनमनुष्ठेयानाम् असद्ग्रहणं सर्वाहितानां सर्वसन्न्यासः सुखानामिति। भवन्ति चात्र अग्र्याणां शतमुद्दिष्टं यद्विपञ्चाशदुत्तरम् अलमेतद्विकाराणां विघातायोपदिश्यते। समानकारिणो येऽर्थास्तेषां श्रेष्ठस्य लक्षणं ज्यायस्त्वं कार्यकर्तृत्वे वरत्वं चाप्युदाहृतं वातपित्तकफानाय च यद्यत् प्रशमने हितं प्राधान्यतश्च निर्दिष्टं यद्व्याधिहरमुत्तमम् एतन्निशम्य निपुणैः चिकित्सां सम्प्रयोजयेत् एवं कुर्वन् सदा वैद्यो धर्मकामौ समश्नुते। पथ्यं पथोनपेतं यद्यच्चोक्तं मनसः प्रियं यच्चाप्रियमपथ्यै च नियतं तन्न लक्षयेत्। मात्राकालक्रियाभूमि देहदोषगुणान्तरं प्राप्य तत्तद्धि दृश्यन्ते ते ते भावास्तथा तथा। तस्मात् स्वभावो निर्दिष्टस्तथा मात्रादिराश्रयः तदपेक्ष्योभयं कर्म प्रयोज्यं सिद्धिमिच्छता। तदात्रेयस्य भगवतो वचनमनुनिशम्य पुनरपि भगवन्तमात्रेयमग्निवेश उवाच यथोद्देशमभिनिर्दिष्टः केवलोऽयमर्थो भगवता श्रुतश्चास्माभिः। आसवद्रव्याणामिदानीमनपवादं लक्षणमनतिसंक्षेपेण उपदिश्यमानं शुश्रूषामः इति। तमुवाच भगवानात्रेयः धान्यफलमूलसारपुष्पकाण्डपत्रत्वचो भवन्ति आसवयोनयोऽग्निवेश संग्रहेणाष्टौ शर्करा नवमीकाः तास्वेव द्रव्यसंयोगकरणतोपरिसङ्ख्येयासु यथापथ्यतमानामासवानां चतुरशीतिन्निबोध। तद्यथा सुरासंवीरतुषोदकमैरेयमेदकधान्याम्लाः षड्धान्यासवा भवन्ति। मृद्विका खर्जूर काश्मर्य धन्वनराजादन तृणशून्यपरूषकाभयामलक मृगलिण्डिका जाम्बव कपित्थ कुवल बदर कर्कन्धु पीलुप्रियाल पनस न्यग्रोधाश्वत्थ प्लक्षकपीतनोदुम्बराज मोद शृङ्गाटकशङ्खिनी फलासवाः षड्विंशतिर्भवन्ति। विदारिगन्धाश्वगन्धा कृष्णगन्धा शतावरी श्यामा त्रिवृद्दन्ती द्रवन्ती बिल्वोरुबूक चित्रकमूलैरेकादश मूलासवा भवन्ति।
शालप्रियकाश्वकर्णचन्दनस्यन्दन खदिर कदर सप्तपर्णार्जुन असन अरिमेद तिन्दुककिणिः शमी शुक्तिशिंशपा शिरीष वैजुलधन्वनमधुकैः सारासवा विंशतिर्भवन्ति पद्मोत्पलनलिनकुमुद सौगन्धिक पुण्डरीकशतपत्रमधुक प्रियङ्गु धातकी पुष्पैर्दश पुष्पासवा भवन्ति इक्षुकाण्डेक्षु इक्षुवालिका पुण्ड्रकचतुर्थाः काण्डासवा भवन्ति पटोलताडकपत्रासवौ द्वौ भवतः तिल्वकलोध्र एलवालुक क्रमुकचतुर्थास्त्वगासवा भवन्ति शर्करासव एक एव इति एवमेषामासवानां चतुरशीतिः परस्परेणासंसृष्टानामासवद्रव्याणामुपनिर्दिष्टा भवन्ति येषामासवानामासुतत्वादासवसंज्ञा द्रव्यसंयोगविभागविस्तारस्त्वेषां बहुविधविकल्पः संस्कारश्च यथा स्वं संयोगसंस्कारसंस्कृता ह्यासवाः स्वं कर्म कुर्वन्ति संयोगसंस्कारदेशकालमात्रादयश्च भावास्तेषां ते समुपदिश्यन्ते तत्तत्कार्यमभिसमीक्ष्येति भवति चात्र मनःशरीराग्निबलप्रदानामस्वप्नशोकारुचिनाशनानां संहर्षणानां प्रवरासवानामशीतिरुक्ता चतुरुत्तरैषा तत्र श्लोकः शरीररोगप्रकृतौ मतानि तत्त्वेन चाहारविनिश्चयै च उवाच यज्ञः पुरुषादिकेऽस्मिन् मुनिस्तथाग्र्याणि वरासवांश्च इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने यज्ञः पुरुषीयो नाम 25 अध्यायः।